श्रीसङ्कटनाशन गणेशस्तोत्रम्। नारदोवाच। ॐ प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्यम् आयुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेत् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत्। संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्व गणेशस्य प्रसादतः। गणेशस्य प्रसादतः। श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपवहे श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवये श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये। अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत विलवः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। उपेतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपवये श्रियं। मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिक्लीतवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह।
आर्द्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दास्योऽस्वान् विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहम् सूक्तं पञ्चदशरचं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत्। कुबेरस्तोत्रम्। ॐ कुबेरो धनदा श्रीदः राजराजो धनेश्वरः धनलक्ष्मीप्रियतमो धनाढ्यो धनिकप्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो दृढव्रतः दिव्यलक्षणसम्पन्नो दीनार्तिजनरक्षकः धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः दयारूपो धर्मबुद्धि धर्मरक्षणोत्सकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसङ्ख्याप्रवर्तकः मान्यश्चेत्ररथाधीशः महागुणगणान्वितः याज्ञिको यजनासक्तः यज्ञभुग्यज्ञरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाढ्यः वियद्गमनमानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्षप्रियतमो विरागी विश्वतोमुखः सर्वव्याप्तो सदानन्दः सर्वशक्तिसमन्वितः सामदानरतः सौम्यः सर्वबाधानिवारकः सुप्रीता सुलभा सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षात् विभवः श्रीविराजितः अश्ववाहनसम्प्रीतो अखिलाण्डप्रवर्तकः अव्ययोऽर्चनसम्प्रीतः अमृतास्वादनप्रियः अलकापुरसंवासी अहङ्कारविवर्जितः उदारबुद्धिरुद्दाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तोमलविग्रहः लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः शङ्खचक्रधरः श्रीमान् परं ज्योतिपरात्परः शमादिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्ना तरुणादित्यसन्निभः दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः विश्वख्यातो वीतभया अनन्तानन्तसौख्यदः प्रातःकाले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभम् श्रियं देवेन्द्रसन्निभम्।